श्री सरस्वती अष्टोत्तरशतनाम स्तोत्रम्। सरस्वती महाभद्रा महामाया वरप्रदा त्रिप्रदा पद्मनिलया पद्माक्षी पद्मवक्त्रिका शिवानुजा पुस्तकहस्ता ज्ञानमुद्रा रमा च वै कामरूपा महाविद्या महापातकनाशिनी महाश्रया मालिनी च महाभोगा महाभुजा महाभागा महोत्साहा दिव्यांगा सुरवंदिता महाकाली महापाशा महाकारा महांकुशा सीता च विमला विश्वा विद्युन्माला च वैष्णवी चंद्रिका चंद्रलेखा विभूषिता च महाफला सावित्री सुरसा देवी दिव्यालंकारभूषिता वाग्देवी वसुधा तीव्रा महाभद्रा च भोगदा गोविंदा भारती भामा गोमती जटिला तथा विंध्यावासा चंडिका च सुभद्रा सुरपूजिता विनिद्रा वैष्णवी ब्राह्मी ब्रह्मज्ञानैकसाधना सौदामिनी सुधामूर्ति सुवीणा च सुरवासिनी विद्यारूपा महाजाया विशाला पद्मलोचना शुम्भासुरप्रथमिनी धूम्रलोचनमर्दना सर्वात्मिका त्रयी मूर्ति शुभदा शास्त्ररूपिणी सर्वदेवस्तुता सौम्या सुरासुरनमस्कृता रक्तबीजनिहन्त्री च चामुण्डा मुण्डिकाम्बिका कालरात्रि प्रहरणा कालाधारा निरञ्जना वरारोहा च वाग्देवी वाराही वरिजासना चित्राम्बरा चित्रगन्धा चित्रमाल्यविभूषिता कान्ता कामप्रदा वन्द्या रूपसौभाग्यदायिनी श्वेतासना रक्तमध्या द्विभुजा सुरपूजिता निरञ्जना नीलञ्जङ्घा चतुर्वर्गफलप्रदा चतुराननसमाग्री ब्रह्मविष्णुशिवात्मिका हंसानना महाविद्या मन्त्रविद्या सरस्वती महासरस्वती तन्त्र विद्या ज्ञानैकतत्परा महासरस्वती तन्त्र विद्या ज्ञानैकतत्परा सरस्वती महाभद्रा महामाया वरप्रदा त्रिप्रदा पद्मनिलया पद्माक्षी पद्मवक्त्रिका शिवानुजा पुस्तकहस्ता ज्ञानमुद्रा रमा च वै कामरूपा महाविद्या महापातकनाशिनी महाश्रया मालिनी च महाभोगा महाभुजा महाभागा महोत्साहा दिव्यांगा सुरवंदिता महाकाली महापाशा महाकारा महांकुशा सीता च विमला विश्वा विद्युन्माला च वैष्णवी चंद्रिका चंद्रलेखा विभूषिता च महाफला सावित्री सुरसा देवी दिव्यालंकारभूषिता वाग्देवी वसुधा तीव्रा महाभद्रा च भोगदा गोविंदा भारती भामा गोमती जटिला तथा विंध्यावासा चंडिका च सुभद्रा सुरपूजिता विनिद्रा वैष्णवी ब्राह्मी ब्रह्मज्ञानैकसाधना सौदामिनी सुधामूर्ति सुवीणा च सुरवासिनी विद्यारूपा महाजाया विशाला पद्मलोचना शुम्भासुरप्रथमिनी धूम्रलोचनमर्दना सर्वात्मिका त्रयी मूर्ति शुभदा शास्त्ररूपिणी सर्वदेवस्तुता सौम्या सुरासुरनमस्कृता रक्तबीजनिहन्त्री च चामुण्डा मुण्डिकाम्बिका कालरात्रि प्रहरणा कालाधारा निरञ्जना वरारोहा च वाग्देवी वाराही वरिजासना चित्राम्बरा चित्रगन्धा चित्रमाल्यविभूषिता कान्ता कामप्रदा वन्द्या रूपसौभाग्यदायिनी श्वेतासना रक्तमध्या द्विभुजा सुरपूजिता निरञ्जना नीलञ्जङ्घा चतुर्वर्गफलप्रदा चतुराननसमाग्री ब्रह्मविष्णुशिवात्मिका हंसानना महाविद्या। मन्त्रविद्या सरस्वती। महासरस्वती तन्त्र विद्या ज्ञानैकतत्परा महासरस्वती तन्त्र विद्या ज्ञानैकतत्परा। सरस्वती महाभद्रा महामाया वरप्रदा त्रिप्रदा पद्मनिलया पद्माक्षी पद्मवक्त्रिका। शिवानुजा पुस्तकहस्ता ज्ञानमुद्रा रमा च वै कामरूपा महाविद्या महापातकनाशिनी। महाश्रया मालिनी च महाभोगा महाभुजा महाभागा महोत्साहा दिव्यांगा सुरवन्दिता। महाकाली महापाशा महाकारा महांकुशा सीता च विमला विश्वा विद्युन्माला च वैष्णवी। चंद्रिका चंद्रलेखा विभूषिता च महाफला सावित्री सुरसा देवी दिव्यालंकारभूषिता। वाग्देवी वसुधा तीव्रा महाभद्रा च भोगदा गोविंदा भारती भामा गोमती जटिला तथा। विंध्यावासा चंडिका च सुभद्रा सुरपूजिता विनिद्रा वैष्णवी ब्राह्मी ब्रह्मज्ञानैकसाधना। सौदामिनी सुधामूर्ति सुवीणा च सुरवासिनी विद्यारूपा महाजाया विशाला पद्मलोचना। शुम्भासुरप्रथमिनी धूम्रलोचनमर्दना सर्वात्मिका त्रयी मूर्ति शुभदा शास्त्ररूपिणी। सर्वदेवस्तुता सौम्या सुरासुरनमस्कृता रक्तबीजनिहन्त्री च चामुण्डा मुण्डिकाम्बिका। कालरात्रि प्रहरणा कालाधारा निरञ्जना वरारोहा च वाग्देवी वाराही वरिजासना। चित्राम्बरा चित्रगन्धा चित्रमाल्यविभूषिता कान्ता कामप्रदा वन्द्या रूपसौभाग्यदायिनी। श्वेतासना रक्तमध्या द्विभुजा सुरपूजिता निरञ्जना नीलञ्जङ्घा चतुर्वर्गफलप्रदा। चतुरानन समाग्री ब्रह्मविष्णु शिवात्मिका हंसानना महाविद्या मन्त्रविद्या सरस्वती। महासरस्वती तन्त्र विद्या ज्ञानैकतत्परा महासरस्वती तन्त्र विद्या ज्ञानैकतत्परा। सरस्वती महाभद्रा महामाया वरप्रदा त्रिप्रदा पद्मनिलया पद्माक्षी पद्मवक्त्रिका। शिवानुजा पुस्तकहस्ता ज्ञानमुद्रा रमा च वै कामरूपा महाविद्या महापातकनाशिनी। महाश्रया मालिनी च महाभोगा महाभुजा महाभागा महोत्साहा दिव्यांगा सुरवन्दिता। महाकाली महापाशा महाकारा महांकुशा सीता च विमला विश्वा विद्युन्माला च वैष्णवी। चंद्रिका चंद्रलेखा विभूषिता च महाफला सावित्री सुरसा देवी दिव्यालंकारभूषिता। वाग्देवी वसुधा तीव्रा महाभद्रा च भोगदा गोविंदा भारती भामा गोमती जटिला तथा। विंध्यावासा चंडिका च सुभद्रा सुरपूजिता विनिद्रा वैष्णवी ब्राह्मी ब्रह्मज्ञानैकसाधना। सौदामिनी सुधामूर्ति सुवीणा च सुरवासिनी विद्यारूपा महाजाया विशाला पद्मलोचना। शुम्भासुरप्रथमिनी धूम्रलोचनमर्दना सर्वात्मिका त्रयी मूर्ति शुभदा शास्त्ररूपिणी। सर्वदेवस्तुता सौम्या सुरासुरनमस्कृता रक्तबीजनिहन्त्री च चामुण्डा मुण्डिकाम्बिका। कालरात्रि प्रहरणा कालाधारा निरञ्जना वरारोहा च वाग्देवी वाराही वरिजासना। चित्राम्बरा चित्रगन्धा चित्रमाल्यविभूषिता कान्ता कामप्रदा वन्द्या रूपसौभाग्यदायिनी। श्वेतासना रक्तमध्या द्विभुजा सुरपूजिता निरञ्जना नीलञ्जङ्घा चतुर्वर्गफलप्रदा। चतुराननसमाग्री ब्रह्मविष्णुशिवात्मिका हंसानना महाविद्या मन्त्रविद्या सरस्वती। महासरस्वती तन्त्र विद्या ज्ञानैकतत्परा महासरस्वती तन्त्र विद्या ज्ञानैकतत्परा। इति श्री सरस्वती अष्टोत्तरशतनाम स्तोत्रं सम्पूर्णम्।